नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः कीर्तनं श्रवणं दानं दर्शनं चापि पार्थिव गवां प्रशस्यते वीर सर्वपापहरं शिवं धृतक्षीरप्रदागावो घृतयोन्यो घृतोद्भवाः घृतनज्जो घृता वर्तास्था मे सन्तु सदा गृहे घृतमे हृदये नित्यं घृतं नाभ्यं प्रतिष्ठितं घृतं सर्वेषु गात्रेषु घृतं मे मनसि गावो ममाग्रतो नित्यं गावः पृष्ठत एव च गावो मे सर्वतच्चैव गवां साम्यहम् वसाम्यहम् इत्याचं य सायं पुरुषः सदा यतह्नातु कुरुते पापं तस्मात् सपरिमुच्यते